కొంచెం ముందు పెట్టుకున్నాను. కొంచెం అందులో నక్షత్రం వేసుకోయ్య. గంధపుష్పాక్షరేర్భిర్చ కలశస్యోపరి హస్తం నిధ
आयुष्यमग्रियं पितुमुञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः सुवर्ण यज्ञोपवीतं समर्पयामि आयनेते परायणे दूर्वा आरोहं तु पुष्पिणीः त्रदाश्च पुण्ड त्राहिमां कृपया देवा शरणागतवत्सला अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष गणाधिपा अपराध सहस्राणि क्रियन्ते अहर्निशं मया दासोऽयम् इति मां मत्वा क्षमस्व गणाधिप मम समस्त अपराधां क्षम्यतां मां रक्षन्तु मम सहकुटुम्बानां सबान्धवानां सपरिवाराणां రక్షంతు. మనసులోని కోరికలు తెలుసుకుని అక్షతల స్వామి వారి దగ్గర వేసి నమస్కారం చేసుకుని కూర్చోండి. కేశవాయ నమః తాగండి. కేశవాయ నమః నారాయణాయ నమః మాధవాయ నమః గోవిందాయ నమః చేపించుకోండి. హస్తం ప్రక్షాళ్య हस्तं प्रक्षाल्य विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः भूतपिशाचाः एते भूमिभारकाः एतेषामविरोधेन ब्रह्मकर्म समारभे. प्राणायामं చేయండి. ओम भूः ओम भुवः ओम सुवः ओम महः ओम जनः ओम तपः ओम सत्यं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्. ओमापो ज्योतिरसोमृतं ब्रह्मभूद्भुवस्सु बलों मम అనుకోండి. ఉపాత్తాదృతక్షక ద్వారా పరమేశ్వరముద్దిశ్య నీళ్ళు పారబోసించండి. ఓం గణానాం త్వా గణపతిగం హవామహే కవిం కవీనాముపమశ్రవస్తమం ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आन शृण्वन्नोतिभिः सीदसादनं श्री वरसिद्धिविनायक स्वामिने नमः. अक्षतలు 3 సార్లుగా వేయండి స్వామి వారి మీద. ధ్యాయామి ధ్యానం సమర్పయామి ఆవాహయామి ఆవాహనం సమర్పయామి నవరత్నఖచిత హేమ సింహాసనం సమర్పయామి పంచామృత స్నానం. కొద్దిగా ఇద్దరు చల్లుకోండి. आप्याय स्वसमेतुते विश्वदस्वमवृष्णियो भवावाजस्य संगधे. ओम तदिक्रावन्नो अकारिषं जिष्णोरश्वस्य वाजिनः सुरभिनो मुखाकरत्प्रण आयोगं शितारिषतु. शुक्रमसि ज्योतिरसि तेजोसि देवोपस्तवितोत्पुनातच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः मधुवातारतायते मुरुक्षरं दिसिन्धवः माध्वीर्नः सन्तोषदीः मधुनक्तमुतोषसि मधुमत्पार्थिवगुं व्रजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागुम् अस्तु सूर्यः माद्दीर्घावो भवन्तु नः. स्वादुः पवस्य दिव्याय जन्मने स्वादुरिन्द्राय सुहवेतु नाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमागुम् अथाभ्यः इति पंचामृतस्नानं समर्पयामि. కింద పెట్టేసి ఈ చెమ్ముతో నీళ్లు చల్లండి స్వామివారి మీద, పాదాల మీద, చేతుల మీద. ओम आपोहिष्टामयो भवस्तान ऊर्जेरधातन महेरणाय चक्षसे यो वस्यवतमोरसस्तस्य भाजयते हनः उषतेरिव मातरः तस्मा अरं गमामवो यस्य क्षया गजिन्वधा. ऋतो भाद्रपदमासे शुक्लपक्षे मध्या नवम्यां वासरः वासरस्तु शुभवासरे शुभनक्षत्रे शुभयोगे शुभकर्मये पुण्यः विशेषण विशिष्टायां शुभतिथौ श्रीमान् गोत्रः शुभतिथौ श्रीमान् गोत्रः सनपगानि गोत्रः वीरभद्रं नामधेयः धर्मपत्न्याः निर्मला नामवत्याः आयुष्याभिवृद्ध्यर्थं कुमारस्य श्रीकांत नामधेयस्य धर्मपत्न्याः नागरत्नं नामवत्याः आयुष्याभिवृद्ध्यर्थं यजमानस्य श्रीमान् गोत्रवत्याः बुच्चम्मा नामवत्याः देह आरोग्यता सिद्ध्यर्थं मम अस्माकं सहकुटुम्बानाम् आयुष्य अभिवृद्ध्यर्थं मम क्षेम स्थैर्य धैर्य
विजय अभय आयुरारोग्य ऐश्वर्य अभिवृद्ध्यर्थम धर्मार्थ काम्य मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थम इष्टकाम्यार्थ सिद्ध्यर्थम राजद्वारे वैमातुराय नमः विमुखाय नमः प्रमुखाय नमः सुमुखाय नमः विघ्नकर्त्रे नमः विघ्नहन्त्रे नमः कृतिने नमः सुप्रदीपाय नमः सुखनितगे नमः सुराध्यक्षाय नमः मंगलस्वरूपाय नमः प्रमदाय नमः प्रथमाय नमः प्राज्ञाय नमः मान्याय नमः महाकालाय नमः विश्वनेत्रे नमः विराट्पतगे नमः श्रीपतगे नमः वाक्पतगे नमः शृंगारिणे नमः आश्रितवत्सलाय नमः मंत्रकृते नमः चामीकरप्रभाय नमः सर्वाय नमः सर्वोपन्यासाय नमः सर्वकर्त्रे नमः सर्वनेत्रे नमः सर्वसिद्धिप्रदाय नमः सर्वसिद्धये नमः पंचहस्ताय नमः पार्वतीनंदनाय नमः प्रभवे नमः कुमारगुरवे नमः सुरारिघ्नाय नमः महागणपतये नमः शिवप्रियाय नमः शीघ्रकारिणे नमः शाश्वताय नमः भवाय नमः बलोद्धिताय नमः भवात्मजाय नमः पुराणपुरुषाय नमः पूष्णे नमः पुष्करोक्षिप्तवारिणे नमः महाबलाय नमः हेरम्बाय नमः लम्बजठराय नमः ह्रस्वग्रीवाय नमः महोदराय नमः मदोत्कटाय नमः महावीराय नमः मंत्रिणे नमः विष्णुप्रियाय नमः भक्तजीविताय नमः जितमन्मदाय नमः ऐश्वर्यकारणाय नमः जयिने नमः यक्षकिन्नरसेविताय नमः गंगासुताय नमः गणाधीशाय नमः गंभीरनिनदाय नमः वटवे नमः अभीष्टवरदाय नमः ज्योतिषे नमः मणिकिंकिनी मेखलाय नमः समस्तदेवतामूर्तये नमः अक्षोभ्याय नमः कुञ्जरासुरभञ्जनाय नमः प्रमोदाय नमः मोदकप्रियाय नमः कान्तिमते नमः धृतिमते नमः कामिने नमः कपिद्दवनसप्रियाय नमः ब्रह्मचारिणे नमः ब्रह्मरूपिणे नमः ब्रह्मविद्यादिदानभुवे नमः मङ्गलप्रदाय नमः अव्यक्ताय नमः अप्राकृतपराक्रमाय नमः सत्यधर्मिणे नमः सख्यै नमः सरसाम्बुदितये नमः महेशाय नमः दिव्यांगाय नमः अग्रगण्याय नमः अग्रपूज्याय नमः अग्रगामिने नमः भक्तनितये नमः पावगम्याय नमः जिष्णवे नमः सहिष्णवे नमः ततोद्धिताय नमः विघातकारिणे नमः विश्वदृशे नमः विश्वरक्षाकृतये नमः कल्याणगुरवे नमः उन्मत्तवेशाय नमः सर्वैश्वर्यप्रदाय नमः समस्तजगदाधाराय नमः श्री विघ्नेश्वराय नमो नमः श्री वरसिद्धिविनायक स्वामिने नमः इति नानाविधपरिमलपत्रपुष्पाणि समर्पयामि वनस्पत्युरिति धूपम्